प्रधानमंत्री श्री नरेंद्र मोदी शुक्रवासरे वीडियो कॉन्फ्रेंसिंग इति माध्यमेन समिट फॉर डेमोक्रेसी इति सम्मेलनं संबोधितवान्। अमुना प्रोक्तं यत् लोकतन्त्रस्य भावना अस्माकं सभ्यतायाः अभिन्नम् अङ्गम् अस्ति। प्रधानमंत्री श्री नरेंद्र मोदी उत्तरप्रदेशस्य बलरामपुरस्य यात्राम् अद्य करिष्यति। प्रधानमंत्री तत्र सरयू नहर राष्ट्रीय परियोजनाम् अपि उद्घाटयिष्यति। अनया परियोजनया पूर्वाञ्चलक्षेत्रे तोयप्लवस्य शुष्कतायाः अनावृष्टिसमस्यायाश्च समाधाने साहाय्यम् अवाप्स्यते। देहरादून नगरे IMA इति भारतीय सैन्य प्रशिक्षण अकादमी इति संस्थानस्य पासिंग आउट परेड इति उत्तीर्णता प्रयाणे सैन्याभिवादनं स्वीकरिष्यति। राष्ट्रपतिः रामनाथ कोविन्दः 68 वैदेशिकभटैः सहिताः 87,300 भटाः उत्तीर्णता प्रयाणे भविष्यन्ति सम्मिलिताः। डीडी उत्तर प्रदेश वाहिन्याः भोजपुरी दर्शकेभ्यः सुखावहाः वार्ताः। दूरदर्शनम् अद्यारभ्य भोजपुरी भाषायां भूरि कार्यक्रमाणां प्रारम्भं करिष्यति। प्रतिदिनं प्रातः 11 वादनतः सार्ध 11 वादनं यावत् रात्रौ 8 वादनतः सार्ध 8 वादनपर्यन्तं भोजपुरी भाषीय कार्यक्रमाणां प्रसारणं भविष्यति। अमेरिका देशेन चीन म्यांमार उत्तर कोरिया देशैः सम्बद्ध जनेषु संस्थासु च व्यापक मानवाधिकार विषयेषु प्रवर्तिताः प्रतिबन्धाः। अमेरिका देशेन साकं कनाडा ब्रिटेन देशाभ्याम् अपि म्यांमार देशे प्रवर्तिताः प्रतिबन्धाः। अभिवादये, अहम् अस्मि सुनीलः जोशी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमंत्री श्री नरेंद्र मोदी उत्तर प्रदेशस्य बलरामपुरस्य यात्राम् अद्य करिष्यति। सविशेषम् इदम् अस्ति यत् प्रधानमंत्री तत्र सरयू नहर राष्ट्रीय परियोजनाम् अपि उद्घाटयिष्यति, येन पूर्वाञ्चलक्षेत्रे तोयप्लवस्य शुष्कतायाः अनावृष्टिसमस्यायाश्च समाधाने साहाय्यम् अवाप्स्यते। साकम् एव अनेन प्रायः 39 लक्षमिताः कृषकाः लाभान्विताः भविष्यन्ति। पूर्वाञ्चलस्य 9 जनपदानां कृषकेभ्यः दिसम्बर 11 बृहद् उपायनम् उपायनीकरिष्यते। प्रधानमंत्री श्री मोदी बलरामपुरस्य निजयात्रायाः अवसरे सरयू नहर परियोजनायाः उद्घाटनं कुरुते। ध्येयमस्ति यत् 1979 वर्षे केवलं जनपदद्वये प्रारब्धा एषा नहर परियोजना सम्प्रति 9 जनपदेषु विस्तारितास्ति, किन्तु दशकचतुष्टयं यावत् एषा परियोजना उपेक्षाग्रस्ता अजायत। प्रधानमन्त्रिणः मोदिनः केन्द्रे प्रशासनारोहणानन्तरम् एतस्याः परियोजनायाः प्रगतिः जाता, येन 40 वर्षाणां कार्यं 4 वर्षेषु एव दृग्गोचरी भवति। प्रधानमन्त्री श्री नरेंद्र मोदी ट्वीट सन्देशे प्रोक्तवान् यत् भवन्तः विदित्वा आश्चर्यचकिताः भविष्यन्ति यत् सरयू नहर राष्ट्रीय परियोजनायाः कार्यं 1979 वर्षे प्रारब्धम् आसीत्, किन्तु दशकानि यावत् एषा परियोजना कदापि पूर्णा नाभूत्। एतस्याः मूल्यम् अवर्धत, जनानां कष्टम् अपि अवर्धत। दशकचतुष्टयेभ्यः अपूर्णा परियोजना वर्षचतुष्टये जाता सम्पन्ना। प्रधानमंत्री श्री नरेंद्र मोदी शुक्रवासरे वीडियो कॉन्फ्रेंसिंग इति माध्यमेन समिट फॉर डेमोक्रेसी इति सम्मेलनं संबोधितवान्। अमुना प्रोक्तं यत् लोकतन्त्रस्य भावना अस्माकं सभ्यतायाः अभिन्नम् अङ्गम् अस्ति। शताब्दीभ्यः प्रवासीय शासनम् अपि भारतीयजनानां लोकतान्त्रिकभावनां नैव न्यूनीकर्तुं प्राभावत्। भारतस्य कथा समस्त विश्वस्य कृते एकः स्पष्टः सन्देशः अस्ति यत् लोकतन्त्रस्य प्रवर्तनं कर्तुं शक्यते। लोकतन्त्रस्य प्रवर्तनं जातं, लोकतन्त्रस्य प्रवर्तनम् अग्रे अपि प्रवर्तयिष्यते। अत्रान्तरे श्री मोदी structural features like multi-party elections, independent judiciary and free media
are important instruments of democracy. However, the basic strength of democracy is the spirit and ethos that lie within our citizens and our societies. Democracy is not only of the people, by the people, for the people, but also with the people, within the people. अत्रान्तरे श्रीमोदी सोशल मीडिया इति सामाजिकसञ्चारसञ्जालस्य क्रिप्टोकरेन्सी इति गुप्तमुद्राणां च प्रौद्योगिकीयक्षेत्राणां वैश्विकमानदण्डनिर्धारणे सम्भूय प्रयासाचरणस्य आह्वानं करोत्, येन तेषाम् उपयोगः लोकतन्त्रस्य सशक्तीकरणे कर्तुं शक्येत। India would be happy to share its expertise in holding free and fair elections and enhancing transparency in all areas of governance through innovative digital solutions. We must also jointly shape global norms for emerging technologies like social media and cryptocurrencies, so that they are used to empower democracy, not to undermine it. देहरादून नगरे IMA इति भारतीय सैन्य प्रशिक्षण अकादमी इति संस्थानस्य पासिंग आउट परेड इति उत्तीर्णता प्रयाणे सैन्याभिवादनं स्वीकरिष्यति राष्ट्रपतिः रामनाथ कोविन्दः। 68 वैदेशिकभटैः सहिताः 87 मिताः भटाः उत्तीर्णता प्रयाणे भविष्यन्ति सम्मिलिताः। कृषकान्दोलनस्य समाप्तेः घोषणायाः पश्चात् अद्यारभ्य दिल्ल्याः सिन्धु गाजीपुर सीम समेतेभ्यः भूरिस्थलेभ्यः आन्दोलनरताः कृषकाः गृह प्रत्यावर्तनं करिष्यन्ति। कृषकनेतृभिः प्रोक्तं यत् जनवरी 15 संयुक्त कृषकमोर्चायाः पुनः भविष्यति उपवेशनं, यत्र निर्णयस्य समीक्षापि भविष्यति। दूरदर्शनम् अद्यारभ्य भोजपुरी भाषायां भूरि कार्यक्रमाणां प्रारम्भं करिष्यति। भोजपुरी भाषा पूर्वीय उत्तरप्रदेशस्य पश्चिमीय बिहारस्य च बहुषु क्षेत्रेषु भाष्यमाणा भाषास्ति। भोजपुरीम् अतिरिच्य एतेषु कार्यक्रमेषु स्थानीयपरम्पराणां, कलानां, साहित्यस्य चापि संरक्षणसंवर्धनार्थं कार्याणि करिष्यन्ते। एतेषां क्षेत्राणां स्थानीयजनाः भोजपुरी भाषायां कार्यक्रम प्रारम्भस्य याचनायाः सम्पूर्तेः अनन्तरम् अतिशय उत्साहिताः सन्ति। सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः भोजपुरी भाषायाम् एकं वीडियो इति श्रव्य दृश्याङ्कनं ट्वीट माध्यमेन प्रेषितवान्। अमुना भोजपुरी भाषायां सन्देशं प्रख्याप्य सूचना प्रदत्ता यत् दूरदर्शन उत्तर प्रदेश इति वाहिन्यां रविवासरतः प्रतिदिनं प्रातः 11 वादनतः 11:30 वादनं यावत् रात्रौ 8 वादनतः 8:30 वादनपर्यन्तं भोजपुरी भाषीय कार्यक्रमाणां प्रसारणं भविष्यति। अमुना सर्वेभ्यः शुभकामनाः अपि प्रदत्ताः। भोजपुरिया भाषा भाई लोगन, अनुराग सिंह ठाकर के सादर प्रणाम। हम सबे खातिर बड़ा खुशी के दिन बाटे कि कल 11 दिसंबर से रोज दिन में 11 से 11:30 बजे तक और रात 8 बजे से 8:30 बजे तक दूरदर्शन उत्तर प्रदेश पर रउआ सबे आपन माटी के बोली भोजपुरी के कार्यक्रम देखब जा। भोजपुरी बोली के मिठास के ता सब केहू कायल बा, ओकरे पर जब भोजपुरिया गीत गवनई आपन क्षेत्र के थाती पर आपन सामाजिक सांस्कृतिक मूल्यन के मुताबिक कार्यक्रम देखे के मिली ता ऐसे बड़बर और का बात हो कि हम रउआ सबे के आश्वस्त करत बानी जाकि दूरदर्शन गोरखपुर से जवन भोजपुरी कार्यक्रम प्रसारित होगी ओमे रउआ सबे भोजपुरी माटी के साद गंध जरूर महूस कर आजा। ए अवसर पर हम रउआ सबे के आपन हार्दिक शुभकामनाएं देत बानी जा। जय हिंद, जय भारत।
CDS इति प्रमुखरक्षाध्यक्षं जनरल बिपिन रावत वर्यं समेत्य तमिलनाडु उदग्र विमान दुर्घटनायां निधनम् उपगतानां सर्वेषामपि 13 जनानाम् अन्त्येष्टिः ह्यः समनुष्ठिता। प्रमुखरक्षाध्यक्षस्य जनरल बिपिन रावत वर्यस्य पार्थिवशरीरं तस्य आवासतः बरार स्क्वायर इति सैन्यसमाधिस्थले समानीतम्, यत्र पूर्णसैन्यसम्मानेन साकं 17 तोप इत्याख्यानाम् अस्त्राणां सैन्याभिवादनप्रदानपूर्वकं बिपिन रावत वर्य अन्तिमः संस्कारः पूर्णपारम्परिकरीत्या विहितः। दिल्ली कैंट इत्यस्य बरार स्क्वायर इति सैन्यसमाधिस्थले यदा भारतमातुः वीरवरस्य पार्थिवशरीरम् अग्नये समर्पितं तदा तत्र स्थिताः सर्वे जनाः रुद्धकण्ठाः साश्रुनयनाश्च आसन्। सर्वत्र बिपिन रावतः अमरो भवेत्, भारतमातुः जयोस्तु इति उद्घोषः गुञ्जति स्म। पूर्णसम्मानपूर्वकं तस्य अन्तिमा यात्रा सम्पन्ना। सैन्यबलत्रयस्य अध्यक्षैः रक्षामन्त्रिणा च राजनाथसिंहेन जनरल बिपिन रावताय श्रद्धाञ्जलयः समर्पिताः। अस्मिन् अवसरे भूरिसंख्यायां सुरक्षाबलभटाः उपस्थिताः आसन्। राष्ट्ररक्षासेवायै समर्पितः वीरभटः ब्रिगेडियर LS लिड्डरस्य पार्थिवशरीरं पञ्चतत्त्वे विलीनं गतम्। तस्य पुत्र्या तस्य पार्थिवशरीराय मुखाग्निः समर्पितः। रक्षामन्त्रिणा राजनाथसिंहेन सहितैः सैन्यबलत्रयस्य प्रमुखैः LS लिड्डराय श्रद्धाञ्जलयः समर्पिताः। प्रतिष्ठितस्य दिल्लीस्थितस्य राष्ट्रीयनाट्यविद्यालयस्य कुलसचिवपदम् अलङ्करोति दिल्ली विश्वविद्यालयस्य संस्कृतभाषानिष्णातः युवविद्वान् नवनियुक्तः डॉक्टर ज्वालाप्रसादः। प्राशासनिकः असौ छात्रकालाद् एव प्राचीनार्वाचीनसंस्कृतनाटकेषु अनुसन्धानपरः रङ्गमञ्चप्रेमी नाट्यकलाप्रसारकश्च अवर्तत। इदं प्रसिद्धं यत् राष्ट्रीयनाट्यविद्यालयः भारतीयनाट्यमञ्चनपरम्परायां स्वकीयं छात्रेभ्यः प्रशिक्षुभ्यश्च आचार्यभरतमुनिविरचितस्य नाट्यशास्त्रस्य अपि पाठ्यक्रमं सञ्चालयति। संस्कृत भाषा नाट्यशास्त्रस्य प्रमुखः सर्वमान्या च अतिसुन्दरी भाषा अस्ति। राष्ट्रीय नाट्यविद्यालये विविधासु भाषासु नाट्यमञ्चनं क्रियते, प्रशिक्षणं च प्रदीयते। अस्मिन् विद्यालये युवानः नाट्यकर्मणि संलग्नाः भवन्ति। विशेषतः संस्कृतनाट्यशास्त्रे तेषां रुचिः प्रबला अस्ति। अत्र भरतमुनेः रचितं नाट्यशास्त्रं पाठ्यक्रमे अपि सम्मिलितम् अस्ति। संस्कृतमयः संस्काराः अत्र छात्रेभ्यः प्रदीयन्ते। संस्कृत नाट्यशृङ्खला परम्परा च भारतीयनाट्यविद्यालयस्य आधारमूला अस्ति। उत्तरप्रदेशशासनस्य धर्मार्थकार्यविभागेन प्रख्यापिताधिसूचना, यस्यां श्रीकाशी विश्वनाथमन्दिरन्यासपरिषदि 5 विद्वांसः चिताः सन्ति। एते प्रख्याताः समाजसेविनः विद्वांसश्च वर्षत्रयावधये श्रीकाशीस्थ विश्वनाथमन्दिरस्य भव्यतायै समुत्थानाय परिष्काराय च कार्यजातानां विधानार्थं परिषदि मन्त्रणां विधास्यन्ति। पंडितः दीपकः मालवीयः, पंडितः प्रसाद दीक्षितः, प्रोफेसर ब्रजभूषण ओझा, प्रोफेसर चंद्रमौली उपाध्यायः, श्री के वेंकटारमणः, घनपाठी च श्रीकाशी विश्वनाथ मंदिर न्यास परिषदः मुख्य क्रियाकलापेषु स्वकीयां सम्मतिं प्रदास्यन्ति। साप्ताहिकी संस्कृतपत्रिका वार्तावली अद्य सायं 6 वादने प्रसारयिष्यते। पुनश्च अस्याः प्रसारणं श्वः प्रातः 7:30 भविष्यति। प्रियदर्शकाः, न विस्मरन्तु भवदीयां प्रियां वार्तावलीं द्रष्टुम्। यथा उक्तं संस्कृतं कठिनम् इति कदापि न चिन्त्यताम्। संस्कृतम् अत्यन्तं सरलम्। ये वयम् अन्याः भारतीयभाषाः जानीमः, सुखेन संस्कृतम् अवगन्तुं शक्नुमः एव। तुम बिन जीवन कैसा जीवन, फूल खिले तो दिल मुरझाए।
एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।